Welcome to LifeGuru. We conduct pujas as per Vedic rituals, connecting you directly to the gods of India's ancient and sacred temples. Experience traditions guided by expert pandits performed in real temple premises. Through our easy-to-use platform, we bridge the distance, bringing the sanctity of sacred spaces directly to your doorstep. We facilitate your devotion with unparalleled ease, ensuring every blessing is yours to receive. Har Har Mahadev, जय गंगा मैया। मैं आचार्य पंडित प्रदीप शास्त्री, काशी बाबा विश्वनाथ की नगरी काशी से लाइव गुरु ऐप से जुड़े हुए सभी भक्तों की ओर से मछली को दाना सेवा करने जा रहा हूं। जिन भक्तों ने मत्स्य सेवा का चयन किया था, उनके नाम सूची इस प्रकार है। हर हर महादेव, जय बाबा विश्वनाथ, जय गंगा मैया। ॐ गङ्गातरङ्गरमणीयजटाकलापं गौरीनन्दनविभूषितवां भागं नारायणप्रियमदङ्गमदाप्यहारं वाराणसीपुरपतिं भज विश्वनाथं। शानन्दमानन्दमनेव सन्दमानन्दकन्दं हृतभावबिन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। हरिः ॐ। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठत् साङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतस्य सानोच्यदन्नेनातिरोहति। एतावानस्य महिमातो ज्यायाश्च पुरुषः पादस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि। त्रिपादूर्ध्व उदैत् पुरुषः पादोऽस्येह भवत् पुनः। ततो विक्रमं विक्रामशासनानशने अभि ततो विराडजायत। विराजो अधिपुरुषः स जातो अत्यरिचत पश्चाद्भूमिमतो पुरः। तस्मादग्न्याः सर्वहुतः सम्भृतं बृहदाज्यां पशुसंचक्रे वायव्यानारण्या ग्राम्याश्च ये। तस्मादग्न्याः सर्वहुतऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे। तस्माज्जजु तस्मादजायत तस्मात् स्वा अजायन्त ये केचो भयादतः गावो हजज्ञिरे। तस्मात् तस्माज्जाता अजावयः तञ्जज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः। तेन देवा अयजन्त साध्यारिखश्च ये। यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहू किमूरु पाद उचेते। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तस्य यद्वैश्यः पद्भ्यां शूद्रो अजायत। चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत। श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। नाभ्या आसीदन्तरिक्षगुं शिश्नोर्द्योः समवर्तत। पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकाम् अकल्पयन्। यत्पुरुषेण हविषा देवाज्जग्नमतन्वत वसन्तोऽस्यासीदाज्यङ्घ्रिमद्मः। शरदभिः सप्तास्यासन् परिधयस्त्रिः सप्त समिधः कृताः। देवाजितघ्नन्तन्वा न अवदनन् पुरुषं पशुं। यज्ञेन यज्ञमयजन्त देवास्थानि धर्माणि प्रथमान्य सन्नाते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। अद्भ्यः सम्भृतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताग्रे। तत्त्वादुपमेति तन्मर्त्यस्य देवतमाजानमग्रे। वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात्। तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय। प्रजापतिशरति गर्भे अन्तरजायमानो बहुधा विजायते। तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तु भुवनानि विश्वा। यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देव अग्रे तदब्दुवन्नजस्तैव ब्राह्मणो विद्यातस्य देव असन्वसे। श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनो व्यातम्। स्नन्निकाळा मुम्मयि काळ सर्वलोकं मयि काळा। हरि ओम मा ओम। हर हर महादेव, जय बाबा विश्वनाथ, जय गंगा मैया। कौशिक गोत्रस्य अभिषेक जहागीरदार यजमानस्य बीज भेंट 51। बंसल गोत्रस्य रौनक केजरीवाल यजमानस्य बीज भेंट 501 रुपया। कश्यपासा गोत्रस्य नरसिंह स्वामी एम यजमानस्य बीज भेंट 101 रुपया। कश्यप गोत्रस्य कपिल सुवर्णा यजमानस्य बीज भेंट 101 रुपया। कश्यप गोत्रस्य नीतू सिंह यजमानस्य बीज भेंट 101। विजया मरुलू गोत्रस्य शर्मिला रेड्डी यजमानस्य बीज भेंट 101। वत्स गोत्रस्य अनुराग यजमानस्य बीज भेंट रुपये 101 यजमानस्य। गोयल गोत्रस्य रतन सुरेखा यजमानस्य बीज भेंट 101 रुपया। सांडिल्य गोत्रस्य उदित उल्हास अमृत राव शिवाली पाटिल यजमानस्य बीज भेंट रुपये 101। सांडिल्य गोत्रस्य उदित उल्हास अमृत राव शिवाली पाटिल यजमानस्य बीज भेंट 101 रुपया यजमानस्य। भारद्वाज गोत्रस्य शयांक मुखोपाध्याय यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप गोत्रस्य स्वीटी बानु यजमानस्य बीज भेंट रुपये 101। गर्ग गोत्रस्य आकाश गर्ग यजमानस्य बीज भेंट 101 रुपया। कश्यप गोत्रस्य राहुल यजमानस्य बीज भेंट 101 रुपया। गोयल गोत्रस्य रतन सुरेखा भारती सुरेखा निकुंज सुरेखा यजमानस्य बीज भेंट रुपये 101। कौंडिन्य शाह गोत्रस्य साई किरण उपाध्यायुल यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप गोत्रस्य नेहा और नवीन यजमानस्य बीज भेंट रुपये 101। दुधेड़िया गोत्रस्य दीपक जैन यजमानस्य बीज भेंट 51 यजमानस्य। कश्यप गोत्रस्य इंद्रनील चक्रवर्ती यजमानस्य बीज भेंट रुपये 101। भारद्वाज गोत्रस्य विनय विजय कुमार पिपले यजमानस्य बीज भेंट रुपये 100 यजमानस्य। कश्यप गोत्रस्य दीपेंद्र यजमानस्य बीज भेंट 1100 यजमानस्य। धनारिया गोत्रस्य अनिल कुमावत यजमानस्य बीज भेंट 101 यजमानस्य। पोनिया गोत्रस्य हिमांशु चौधरी यजमानस्य बीज भेंट रुपये 251। चंदौसिया तिवारी गोत्रस्य विवेक तिवारी यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप गोत्रस्य नीरू दुआ यजमानस्य बीज भेंट 51 यजमानस्य। कौशल गोत्रस्य RKBM यजमानस्य बीज भेंट 251 रुपये। राविया गोत्रस्य दिलीप कुमार सांभिया यजमानस्य बीज भेंट 51 यजमानस्य। भारद्वाज गोत्रस्य सुरेश जगीरी लाल कुंद्रा यजमानस्य बीज भेंट 101 यजमानस्य। रूपावत गोत्रस्य दिनेश कुमार पाटीदार यजमानस्य बीज भेंट 101 यजमानस्य। कश्यप गोत्रस्य रवि लाल यजमानस्य बीज भेंट 101 यजमानस्य। कश्यप गोत्रस्य भाविन हेमराज परमार यजमानस्य बीज भेंट 51 यजमानस्य। कौंडिन्यसा गोत्रस्य रविपति राजशेखर यजमानस्य बीज भेंट 51 यजमानस्य। कौचस्य राशि कर्कट गोत्रस्य चौधरी सुभाष चंद्र मिश्रा यजमानस्य बीज भेंट 101 यजमानस्य। गौतम गोत्रस्य जिग्नेश पाढ़ियार यजमानस्य बीज भेंट 2100 रुपया यजमानस्य। शिवा गोत्रस्य वृंदा सरवना यजमानस्य बीज भेंट 51 यजमानस्य। कश्यप गोत्रस्य रिधम जे यादव यजमानस्य बीज भेंट 101 यजमानस्य। सोमनला गोत्रस्य जी भानुमति यजमानस्य बीज भेंट 101 यजमानस्य। सांडिल्य गोत्रस्य राम मिश्रा यजमानस्य बीज भेंट 101 रुपया यजमानस्य। कश्यप गोत्रस्य हर्षिवा यजमानस्य बीज भेंट 51 रुपये यजमानस्य। दुधोरिया गोत्रस्य अरिहंत यजमानस्य बीज भेंट 251 रुपया। कश्यप गोत्रस्य विनोद यजमानस्य बीज भेंट रुपये 51 यजमानस्य। कश्यप गोत्रस्य अंकिता मजूमदार यजमानस्य बीज भेंट रुपये 51 यजमानस्य। सवर्णो गोत्रस्य दिलीप मजूमदार यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप गोत्रस्य विशाल शुक्ला यजमानस्य बीज भेंट 101 रुपये यजमानस्य। वत्स गर्ग गोत्रस्य देवा दुबे उपासना शुक्ला यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप गोत्रस्य अमित प्रजापति यजमानस्य बीज भेंट रुपये 51 यजमानस्य। झिंगा प्लस महाईच प्लस झिंगा प्लस महाईस स्वयं प्लस पति यजमान गोत्रस्य क्षमा वर्मा यजमानस्य बीज भेंट रुपये 101 यजमानस्य। खोईवाल गोत्रस्य कैलाश चंद्र खोईवाल यजमानस्य बीज भेंट रुपये 101 यजमानस्य। आदि भारद्वाज गोत्रस्य जितेंद्र कुमार शर्मा यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप गोत्रस्य सुशीला शास्त्री सा परिवार यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप गोत्रस्य अभिजीत भट्टाचार्य यजमानस्य बीज भेंट रुपये 101 यजमानस्य। नन्नोल्ला गोत्रस्य रेणाति राजाशेखर रेड्डी और परिवार यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कौशिक गोत्रस्य सताक्षी शर्मा यजमानस्य बीज भेंट रुपये 51 यजमानस्य। अत्रेय गोत्रस्य अत्रेय गोत्रस्य रमेश कुमार शर्मा यजमानस्य बीज भेंट रुपये 101 यजमानस्य। पांडव गोत्रस्य ध्रुव यजमानस्य बीज भेंट रुपये 251 यजमानस्य। कौशिक गोत्रस्य नचिकेत गोविंद्र चाबू चाबू कस्वर यजमानस्य बीज भेंट रुपये 51 यजमानस्य। पिल्ला गोत्रस्य समिता यजमानस्य बीज भेंट रुपये 51 यजमानस्य। मातृसुरा गोत्रस्य वैभव गांधी यजमानस्य बीज भेंट रुपये 51 यजमानस्य। कहलोन गोत्रस्य हर्षदीप सिंह यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप गोत्रस्य संजीव साहू यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कुशल गोत्रस्य प्रीति संजय कपूर यजमानस्य बीज भेंट रुपये 101 यजमानस्य। जाट सिंह गोत्रस्य सतेंद्र पाल सिंह यजमानस्य बीज भेंट रुपये 251 यजमानस्य। कश्यप गोत्रस्य मंजू शर्मा यजमानस्य बीज भेंट रुपये 101 यजमानस्य। हरद्वार गोत्रस्य विवेक जागी यजमानस्य बीज भेंट रुपये 101 यजमानस्य। सिंघल गोत्रस्य राकेश यजमानस्य बीज भेंट रुपये 1 यजमानस्य। कश्यप गोत्रस्य रितिका रजनी महेश यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप गोत्रस्य अनिल महादेव बरगजे यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप गोत्रस्य मोनी दीपराज यजमानस्य बीज भेंट रुपये 51 यजमानस्य। देव मुरारी गोत्रस्य बनवारी लाल वैष्णव यजमानस्य बीज भेंट रुपये 101 यजमानस्य। देव मुरारी गोत्रस्य बनवारी लाल वैष्णव यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप गोत्रस्य सिद्धार्थ हजारिका यजमानस्य बीज भेंट रुपये 251 यजमानस्य। भारद्वाज गोत्रस्य सुरेश्वर भट्टाचार्य यजमानस्य बीज भेंट रुपये 101 यजमानस्य। मिगलानी गोत्रस्य रूपी यजमानस्य बीज भेंट रुपये 251 यजमानस्य। माहित नाही गोत्रस्य श्री उत्तम राव रुक्मणी बाई सटवाजी कावठे परिवार यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप पुत्रस्य अमित कुमार पटेल यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप पुत्रस्य अमित कुमार पटेल यजमानस्य बीज भेंट 51 यजमानस्य। अत्रेया गोत्रस्य पुनीत राज एपी यजमानस्य बीज भेंट 101 यजमानस्य। गौतम पुत्रस्य आशीष यजमानस्य बीज भेंट रुपये 101 यजमानस्य। गौतम पुत्रस्य अभिषेक मिश्रा बीज भेंट रुपये 101 यजमानस्य। सौकालीन गोत्रस्य प्यारी घोष यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप पुत्रस्य सुमित शर्मा यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप पुत्रस्य राजेश पाटिल यजमानस्य बीज भेंट रुपये 101 यजमानस्य। कश्यप पुत्रस्य मथुरा कलाबाई गणेश। ज्योति जयस अक्षरा यजमानस्य बीज भेट ₹101 यजमानस्य कस्य पुत्रस्य समर्थ गोपाल तवलेकर यजमानस्य बीज भेट ₹101 यजमानस्य व्यग्रपदे गोत्रस्य आरती सिंह यजमानस्य बीज भेट ₹101 यजमानस्य कस्य गोत्रस्य अजित विक्रम भाई पटेल यजमानस्य बीज भेट ₹101 यजमानस्य गौतमस्य गोत्रस्य अल्पना पात्रा यजमानस्य बीज भेट ₹101 यजमानस्य कस्य पुत्रस्य राजीव सिन्हा यजमानस्य बीज भेट ₹101 यजमानस्य कस्य पुत्रस्य जयमा यजमानस्य बीज भेट ₹101 यजमानस्य कस्य पुत्रस्य हरेन्द्र कुमार गणेश भाई ठाकुर परिवार यजमानस्य बीज भेट ₹101 यजमानस्य कस्य पुत्रस्य अनिता यजमानस्य बीज भेट ₹101 यजमानस्य बोधरा गोत्रस्य मंगलचंद्र यजमानस्य बीज भेट ₹101 यजमानस्य वत्स्य गोत्रस्य अजय कुमार सिंह यजमानस्य बीज भेट ₹101 यजमानस्य काशी अप्पा गोत्रस्य शांता देशपांडे यजमानस्य बीज भेट ₹101 यजमानस्य गरलास गोत्रस्य गीतांजलि पुरी यजमानस्य बीज भेट ₹101 यजमानस्य यादव गोत्रस्य डॉक्टर राम नरेश यादव 1/10 दाली प्रभाग कॉलोनी लखनऊ यूपी 226001 यजमानस्य बीज भेट ₹101 यजमानस्य कस्य भारद्वाज गोत्रस्य बोनानी मुखर्जी चटर्जी यजमानस्य बीज भेट ₹101 यजमानस्य गोपाल गोत्रस्य रश्मि चौहान यजमानस्य बीज भेट ₹101 यजमानस्य कस्य गोत्रस्य वीणा सगा यजमानस्य बीज भेट ₹101 यजमानस्य साहब परमार गोत्रस्य अशोक केपी गाड़ा यजमानस्य बीज भेट ₹101 यजमानस्य बलिखल्ल गोत्रस्य विजय जयंती लाल शाह यजमानस्य बीज भेट ₹101 यजमानस्य बर्दुलसा गोत्रस्य माधवी यजमानस्य बीज भेट ₹101 यजमानस्य त्रिगोत्रस्य शशांक बहेकर यजमानस्य बीज भेट ₹101 यजमानस्य कस्य गोत्रस्य रजनी यजमानस्य बीज भेट ₹101 यजमानस्य भारद्वाज गोत्रस्य BN Badri Narayan यजमानस्य बीज भेट ₹101 यजमानस्य बस्या गोत्रस्य सत्यप्रकाश मिश्रा यजमानस्य बीज भेट ₹101 यजमानस्य कसा गोत्रस्य संगम शाह यजमानस्य बीज भेट ₹101 यजमानस्य गर्ग गोत्रस्य अमर चंद्र गर्ग यजमानस्य बीज भेट ₹101 यजमानस्य नागस्य गोत्रस्य अविनाश बेहरा अक्षय कुमार बेहरा डाली बेहरा नरेंद्र कुमार स्वाइन यजमानस्य बीज भेट ₹101 यजमानस्य नावेदिया ओसवाल जैन गोत्रस्य विकास जैन यजमानस्य बीज भेट ₹101 यजमानस्य मोदगिल गोत्रस्य भवानी दत्त यजमानस्य बीज भेट ₹101 यजमानस्य भारद्वाज गोत्रस्य सोनिया सलाथिया यजमानस्य बीज भेट ₹101 यजमानस्य कस्य गोत्रस्य दिनेश रखोलिया यजमानस्य बीज भेट ₹101 यजमानस्य कस्य गोत्रस्य मगुआ लायक यजमानस्य बीज भेट ₹101 यजमानस्य जमदग्न्य गोत्रस्य शरद प्रभाकर पीठस्य यजमानस्य बीज भेट ₹101 यजमानस्य कौशल गोत्रस्य अशोक नारायण कपूर यजमानस्य बीज भेट ₹101 यजमानस्य कस्य गोत्रस्य राजीव सिन्हा यजमानस्य बीज भेट ₹101 यजमानस्य मित्तल गोत्रस्य संजय गुप्ता यजमानस्य बीज भेट ₹101 यजमानस्य अम्कुल्ला गोत्रस्य जी श्रीधर रेड्डी यजमानस्य बीज भेट ₹101 यजमानस्य बस्ता गोत्रस्य राजश्री कुमठेकर यजमानस्य बीज भेट ₹101 यजमानस्य कस्य गोत्रस्य प्रीति मनोज कुमार भावदार यजमानस्य बीज भेट ₹101 यजमानस्य गौतम गोत्रस्य दीपक मोहंती यजमानस्य बीज भेट ₹101 यजमानस्य उपमन्यु गोत्रस्य कुसुम कपूर यजमानस्य बीज भेट ₹101 यजमानस्य कस्य गोत्रस्य मनीष कुमार यजमानस्य बीज भेट ₹101 यजमानस्य कस्य गोत्रस्य कृष्णदास यजमानस्य बीज भेट ₹101 यजमानस्य वशिष्ठ गोत्रस्य हेमंत कुमार पट्टा यजमानस्य बीज भेट ₹101 यजमानस्य कौशल और संडल गोत्रस्य अनिदिता भूमिका राधिका कपूर जयंती राय बासु और रघुवीर कपूर यजमानस्य बीज भेट ₹101 यजमानस्य गौतम गोत्रस्य हिमांशु देसाई गौतम यजमानस्य बीज भेट ₹101 यजमानस्य कौचस्य राशि कर्कट गोत्रस्य चौधरी सुभाष चंद्र मिश्रा यजमानस्य बीज भेट ₹101 यजमानस्य गुप्ता गोत्रस्य माधवन सिंगल यजमानस्य बीज भेट ₹101 यजमानस्य। हरि ॐ मागणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। पदो मम आहमजानि गर्भधम त्वमजासि गर्भधामा गायत्री तुष्टुजगत्यानुष्टुपङ्क्त्या सह बृहत्स्नेहा ककुसूचीभिः शम्यन्त्वा द्विपदाजाश्च त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च विछन्दाः सूचीभिः सम्यन्त्वा सह सोमाः सह छन्दसा वृतः सह प्रमारिकयः सप्तदैत्यः पूर्वे कां पन्थामनुष्य धीरा अन्नवाले विरेरत्योनस्मिन् जाग्रतो दूरमुदैति दैवन्तदुच्यते तथैवैति दूरं गमज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपसो मनीषिणो जन्मे कृण्वन्त विदते कुदीराः यदपूर्वं क्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुकारधिरत्वा निवजन्मनुख्यान्ये नीयते सुप्रभाजिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतिष्ठत्वाद्यतिष्ठदाङ्गुलम् पुरुष एवीजगुं सर्वं यद्भूतं यक्षभाभ्यां उतामृतस्येशानोज्जतन्नेनातिरोहति एतावानस्य महिमातो जायास्य पुरुषः पादोऽस्य त्वा भूतानि त्रिपाद्यामृतं दिविः त्रिपादूर्ध्व उदयत् पुरुषः पादोऽस्येह भवत् पुनः ततोऽपि विक्रामशासनानसने अभि ततो विराट जायत विराजो अधिपूरुषः स जातो अति अर्यत पश्चात् भूमिमतो पुरः वियतो पुरः त्रिपादूर्ध्व उदयत् पुरुषः पादोऽस्येह भवत् पुनः ततोऽपि विक्रमशासनानसने अभि ततो विराट जायत विराजो अधिपूरुषः स जातो अत्यर्यत पश्चात् भूमिमतो पुरः तस्मात् ज्ञासद्बहुतः संभृतं मृगदाज्याम् पदोस्तां चक्रे वायव्यानारण्या ग्राम्याश्च ये तस्मात् ज्ञासद्बहुतरिचः सामानि यद्निरे छन्दागुंसि यद्निरे। तस्मादज तस्मादजायत तस्माद् स्व अजायन्त जीके चोभयाततः गावो हजनिरे तस्मात् तस्माजात अजावयः तन्यद्रम्बरीकप्रोक्षन् पुरुगञ्जातं ग्रतः तेन देव अयजन्त साध्यादिकंश्च जेजत्पुरुषं व्यदयुः कतिधाव्यकल्पयन् मुखं किं स्यासीत् किं बाहु किमूरु पाद उचीयते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तस्य यद्वैस्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो चक्षुषोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षकुं शीष्णोर्ध्योः समवर्तता पृथिव्यां भूमृदितः श्रोत्रा तथा लोकाम् अकल्पयन्नाजत्पुरुषेण हविगादिवाजग्नमतन्वद वसन्तोऽस्यासीदाज्यङ्घ्रीक्मद्मः। हर हर महादेव। मछलियों को दाना डालने से कई फायदे होते हैं, खासकर ज्योतिष और वास्तुशास्त्र की मान्यताओं के अनुसार ऐसा करने से धन लाभ, कर्ज से मुक्ति, सुख समृद्धि और ग्रहों के दोषों से राहत मिलती है। मैं गंगा मैया प्रार्थना करता हूँ कि लाइव गुरु ऐप से जुड़े हुए सभी भक्तों की सारी मनोकामनाएं पूर्ण करें। हर हर महादेव, जय गंगा मैया। We hope you felt the blessings of this sacred puja. Thank you for joining us. To experience more divine moments and connect with countless sacred rituals, visit liveguru.app. Hari Om.